अंगं हरे पुलकभूषणमाश्रयन्तीं भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय। वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् मुग्ध्वा मुहुर्विदधि वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोन्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय। विश्वामरेन्द्रपदविभ्रमदानदक्षमानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्नशीदतु मयि क्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिराय। अमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनाय। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तटिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्तिं भद्राणि मे दिशतु भार्गवनन्दनाय। बाह्वन्तरे मुरजितहस्रितकौस्तुभेया हारावलीलहरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमामहतु मे कमलालयाय। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाधिनि मन्मथेन मय्यापतेत्तदिह मन्धरमीक्षणार्थं मन्दालसञ्चमकरालय कन्यकाया दद्दादयानुपवनो द्रविणं मुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममपनीय चिराय दूरं नारायणप्रणयिनीं नयनाम्बुवाः इष्टाविशिष्टमययोऽपि यया दयार्द्रदृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरिदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टराया। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सार्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै
नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिजं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधिः सेवकस्य सकलार्धसम्पदाः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवळतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्टस्रग्वाहिनीं विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषां लोकाधिनाथगृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्णतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवीमध्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्भोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासन पाणिना ललाटे लिखितामक्षरपङ्क्तिमस्य जन्तो परिमार्जय माता रङ्घ्रिणाते धनिकद्वारनिवासदुःखदोग्ध्रीम् अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारे कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिरमुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिकात् गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुध भाविताशया इति श्री शङ्कराचार्यविरचितं कनकधरास्तोत्रं सम्पूर्णम्।